लक्ष्मीसहस्रं तृतीयस्तवकः। श्रेये शेषाचलमनेः सार्ङ्गिनो हृदयङ्गमाम् अनुगम्बामिवागम्बाम् अम्बामम्बुजवासिनीं श्रेये शेषाचलमनेः सार्ङ्गिनो हृदयङ्गमाम् अनुगम्बामिवागम्बाम् अम्बामम्बुजवासिनीं कल्याणदिव्यकरुणादिगुणाम्बुराशे काङ्क्षादिकाप्युदयदायि कडाक्षलेशे भद्राय दैत्यजिदुरः कृतनित्यवासे भक्तिस्थिरेण मनसा भवतीमुपासे नालीगसम्भव भवादिसुराभिवन्द्ये नानाविधा कृतः वाङ्मयमौलिवेद्ये पादोदिपुत्रिपदि वक्षसि नित्यहृद्ये वादीमनन्य शरणो भवतीं प्रपद्ये सय्यागृहं तव पिता जगदां नियन्दुः प्रादात्रिकेकैदरः पुनरङ्गभूषा वक्षस्य मुष्य वरदे त्वमवस्थितादत् वालम्प्यमम्ब भवदीयम् अनन्यलभ्यां प्रादुर्विदोर्वसु स्मृदत्य सखेषु पद्मेषु आस्ते रमेत्यभयसः प्रशमाय नूनं सोदर्यकौस्तुभसुभावगं मप्तिकन्ये वक्षस्तव मा वससि वेङ्कटनायकस्य भगवदः प्रदिको कृतिमास्मभूत् समुदयद्वृजिनेषु जनेष्वितीम् अवहिता जगदम्ब हिदाय नः हृदयमेव हरेरधिदिष्टसीं पणिशैलपदे स्तमिन्दिरे भवसि प्राणसमेधि साम्प्रदम् अमुना भवदीयदस्वयं हृदये प्राणपदे निवेशिता त्वपदेरुरस्तलस्ता कमले तत्कलसङ्गगर्भमुक्तैः सुशिहारमहः सुरस्रवन्दी सलिलैरम्ब सदाभिशिष्यसे त्वम् कुमारी श्रीक्षिप्राप्तेः कुसुमसुकुमाराङ्गी भवती नवं पद्मं सद्म प्रतिमरमणीयं विजहति शरण्ये त्रातुं नः चरण चरण सरकिन सरकिनकणं कौस्तुभशिला கடோரம் காடோரக ஸ்ரயசி கிருபயா கைதப ரிபோஹோ ஸ்ரீவத்சாங்கம் சிரதரமுகக சீமகோஷ்டம் முராரேகே அத்யாசீனாம் அனகஹ ரிதோதாரகாந்த்யாபிராமம் கல்யாணித்வாம் சுலபம் அமிர்தம் संश्रितानां दुहानां श्रीराम्बोधेः समुसितवतीं ब्रूमहे कामधेनुम् विश्वादीतो जयति वृजिनह्रासदेवासुदेवः पद्मेदस्याभ्युपरि महिमा भासते दावकीनः क्षेत्रज्ञानां हृदयमनिशं कञ्चनाबोधि शेदेदस्याभित्वं कृतिकृततमो राजसे यत् वीक्षन्ते ये वेङ्कटक्ष्मा प्रदिन्दोः सूरस्थाने शोभमानामिह त्वां दुक्तोदन्वत् पुत्रि दिव्यं पदं ते सूरस्थानं
हन्दभित्वा विशन्ति बलिवशुमुषः प्रकर्षात् उत्सोरस्थलमुपेत्य कमले त्वम् अस्माकम् अबधकानां हरेसे चिरकालसञ्चिदानर्दान् शिशिलेका भवति ससीरप्ते रुक्कदे दयोत्राद्या धारयति कृष्णमन्दः कृष्णेनान्दस्तु धार्यते सरमां वनमालामुषितां विश्वविभोः भुजदमालविडम्बान्धः कामभिकनकलदां त्वां कलसाकुबारकन्ये कन्यके मन्ये परमधुलसीदमनके वनमालाप्तं सुलक्ष्मणाकालिदं कलयसि सत्रूपयुतं कमले वक्षो हरेर्महारामम् दृष्टात्मप्रतिबिम्बितेषु मनिषु द्राकिन्दिरे मास्मभूत् अन्तःस्तेष्वबलान्तरस्थितिधियां कोपस्तवेत्यच्युतः सङ्गोन्मेषकदा पदाधिपतितं संत्यक्तरत्नान्तरः तं त्वं सोदरमेव कौस्तुभमणिं दत्ते भुजाभ्यन्तरे सस्नेहपूर्तिरुदितधृत शोभसेवः दीप्तो हरेरुरसी देवी दवेष्टकेः अस्माकम् अन्तरदमः प्रशमय्य मुक्तेः मार्गं प्रकाशयतु कौस्तुभरत्नदीपः सरजिजनिलयाभिवैभवेन स्फुरसि निरेण सीमानसे मुनीनाम् उरसि मुररिभो रुबोडहारे शिरसि च देवी किराम्बूपुरादनीनाम् शुभश्रीवत्साङ्गं सुशिरुशिरहारं मुररिभोः दमालाभं वक्षस्थरलवनमाला सुरबिलं परिष्कुर्वाणां त्वां भवजलदिशोषाय कलये जगन्मातः प्रातस्तनजलज दाह्यादवदनाम् प्राचीनवाक्परिषदां परदत्वचिन्तां व्यालेन्द्रभूधरपदेर्व्यपनेदुकामः कान्तो बिभर्ति भवतीं कलशाब्दिकन्ये पूषा विशेषमिव देवि भुजान्तराले स्वभावादून्मीलद्वकुलसुमनः कोमलधनोः दवक्लेशाशङ्का कुलिदहृदये नाभिहरिणां त्वदाक्रान्तेहन्त युधसि मुरः अम्ब उलगा न शक्यन्ते पद्मे न खलु सुलभः कण्डकजयः निरत्ययं नीलमहो निदानं कान्तं मुगान्तपिदमिन्दिरे त्वं निरञ्जनैरेव जनैर्गृहीतं वीक्ष्य स्थिता वक्षसि रक्षितुं किं जननि पुष्यसि दामरसम्पदं विदनुषेस न दामरसम्पदम् परमुरस्फुरन प्रतिरोधिनं परमुरः स्फुरणं नयसे अद्भुतं यदि नाम विष्णुवक्षः क्षणमध्यक्षः समामयित् रमे त्वाम् आगस्विनस्तदा
नः नैवारशिप्यदु पुष्मलो नादः हृदये कमलदलाक्षी त्वद्भक्तलाक्षीयलक्ष्म भवतीं च ददुदूष्मलोभि कृष्णोभिः अधिकारुण्यं वहत्य हिरीशः इति श्रीमद्वेङ्कटात्वरी विरचिते श्रीलक्ष्मीसहस्रे वक्षस्थलावस्थानस्तबकः तृतीयः।